ध्यानम् ओम ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानम् विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् ॐ कालहर कष्टहर दुःखहर दारिद्र्यहर सर्वपापहर हर महादेव ॐ श्री गणेशाय नमः श्री सरस्वत्यै नमः श्री वेदपुरुषाय नमः श्री गुरुभ्यो नमः हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णीहा काकुप्सूचि शम्यन्तु त्वा द्विपदा जाश्चतुःपदास्त्रिपदा जाश्च खट्पदाः विच्छन्दा जाश्च सच्छन्दाः शुचिभिः शम्यन्तु त्वा सहस्तो माः सह छन्दस आवृतः सह प्रमा अरिखयः सप्तदैव्याः पूर्वेखां पन्था मनुदृश्यधीरा अन्नवाले भीरे रथ्यो नर्ष ॐ जज्जाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो जज्ञे कृण्वन्ति विदथे क्षुधीराः जत पूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्त तरमृतं प्रजासु जस्मान्न अरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविख्यत्परिगृहीतममृते न सर्वं मा जेन जज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचः सामजजुगुङ्खि जस्मिन् प्रतिष्ठिता रथना भाविवाराः जस्म्युश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुकियान्नेनीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठन् जदजिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ मा सहस्रशीरिखा पुरुखः सहस्राक्षः सहस्रपात स भूमिगुं सर्वत स्मृतवात्यतिष्ठद्दशाङ्गुलम् पुरुख एवेदगुं सर्वं जद्भूतं जच्च भाव्यम् उतामृततवश्येषानो जदन्नेनातिरोहति एतावानस्य महिमातोज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयित्पुरुखः पादोऽस्येह भवत्पुनः ततो विखवं व्यकरामत्सासनानशने अभि ततो विराट जायत विराजो अधिपूर
रुखः स जातो अत्यर्च्या तपश्चात् भूमिमथो पुरः तस्माद् यज्ञात् सर्वहूतः संभृतं पृखदाज्यम् पशुस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद् यज्ञात् सर्वहूत अरिचः सामानि जदनीरे छन्दागुंसि जदनीरे तस्माद्याजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भजादतः गावो हजदनीरे तस्माद्जाता अजावयः तञ्जन्यं बरेहि क्षिप्रोक्षन् पुरुखं जातमगरतः तेन देवा अयजन्त साध्यारिक यच्च जे जत्पुरुखं व्यदधुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जदवैश्यः पदभ्याङ्गुंशोद्रो अजायत चन्द्रमा मनसो जातशक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्षणोर्द्यौः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात्तथा लोकाम् अकल्पयन् जत्पुरुखेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रीखम इधमः शरद्धविः सप्तास्यासन् परिधय स्त्रीः सप्तसमिधः कृताः देवा जद्यज्ञन्तन्वाना अवधनन् पुरुखं पशुम् जदनेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सजन्त जत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्ततग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते जनाय प्रजापतिशरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जा तो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न जस्त्वैवं ब्राह्मणो विद्यात्तस्य देवा असन्वशे श्रीश्चते लक्ष्मीश्च पत्न्या वहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इषणन्निखाणामुम् इखाण सर्वलोकम् इखाण हरिः ॐ आशुः शिशानो बृखभो न भीमो घना घनः क्षोभणशरखणीनाम् संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेन निमिखेण जिष्णुना जुत्कारेण दुश्यवनेन जिष्णुना तदिन्द्रेण जयत तत्साधवञ्जुधो नर इखुहस्ते न वृषणा स इखुहस्तैः स निखङ्गिभिर्वशी सगुंसृष्टा सायुध इन्द्रो गणेन सगुंसृष्टजित्सो मापाबाहु सर्ध्युग्रधन्वा प्रतिहिता भीरस्ता बृहस्पते परिदीया रथेन रक्षोहामितराम् अपबाधमानः प्रभञ्जन्त सेनाः प्रमृणो जुधा जयन्नस्माकमेध्यविता रथान
नाम्मा बलविन्यायस्था वीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं गोविदं वज्रबाहुं जयन्तमजम प्रमृणन्तमोजसा इमग्गुंस जाता अनुवीर यध्वमिन्द्रगुंसखायो अनुसगुंरभद्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुःशवनः प्रीतना खाडयुध्योऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तवगरम् इन्द्रस्य वृषणो वरुणस्य राज्ञ आदित्यानां मरुतागुंशर्ध उग्रं महामनसां भुवनश्यवानां घोखो देवानां जयतामुदस्थात उद्धरिखयमघवन्नायुधान्युत्सतवानां मामकानां मनागुंसि उद्भृतराहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते कुद्वजे क्वस्माकं जा इखावस्था जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताह वेखु अमीखां चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यपवे परेहि अभिपरेहि निर्दहरिषु शोकैरन्धेनामितरास्तमसा सचन्ताम् अवसृष्टा परापत शर्व्ये ब्रह्म शगुंसिते गच्छामितरान् प्रपद्यस्वमामीखान् कञ्च नोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तो बाहवो नाधृक्या जथा सथ असौजा सेना मरुतः परेखामभियैति न ओजसा स्पर्धमाना ताङ्गूह ततमसा पव्रतेन जथामि अन्यो अन्यन्न जानन्न जत्र बाणाः सम्पतन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाः शर्म जच्छतु मर्माणि ते बर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्बरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु हरिः ओम् बिभ्राट् बृहत् पिबतु सोम्यम् अथवायुर्दधद्यज्ञपतावविहृतम् बातजूतो जो अभिरक्षति तमना प्रजाः पुपोखपुरुधा विराजति उदुतियञ्जात वेदसन्देवम् वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकचक्षसा भूरण्यन्तम् जनाम् अनु त्वं वरुण पश्यसि दैव्यावधवर्जु आगतगुंरथेन सूर्यत्वचा मध्वाजज्ञगुंसमञ्जाथे तं प्रत्नथायं वेनश्चित्रं देवानां तं प्रत्नथा पूर्वथा विश्वथे मथा ज्येष्ठता तिम्बरेहि खादगुंसवर्वितं प्रतीचीनं बृजनन्दो हसे धुनिमाशुञ्जयन्तमनुया सुवर्धसे अयं वेनशोदयतृष्णिगर्भाज्योतिर्जरायुरजसो विमाने इममपागुंसङ्गमे सूर्यस्य शेषोन्नभ्यपरामतिभिरिहन्ति चितरं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुंसौर्ज आत्मा जगतस्तस्थुखस्य आ न इडाभिर्विदथे सुषष्टिभिश्वा नरः सविता देव एतु अपि जथा चुवानो मत्सथानो विश्वं जगदभिपितवे मनीखा जदद्यगच्छभृतृहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते वशे तरणिर्विश्वदर्शतो ज्योतिकृदसि सूर्य विश्वमाभासि रोचनम्
तत्सूर्यस्य देवत्वं तन्महित्वं मधिया कर्तोर्भिततगुं संजभार जदेदा युक्ता हरितः सदस्थादाद्रात्री वासस्तनुते सीमसमयि तन्मित्रस्य वरुणस्य विचक्षे सूर्योरूपं कृणुते द्योरुपस्थे अनन्तमन्यद्रुषदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति बणमहाँ असि सूर्यबडादित्य महाँ असि महस्ते सतो महिमा पनस्यते धा देव महाँ असि भट्सूर्यस्रवसा महाँ असि सत्रा देव महाँ असि मह्ना देवा नाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं मा श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्न दीधिमा अद्या देवा उदिता सूर्यस्य निरगुंहसः पिप्रेता निरवद्यात तन्नो मित्रो वरुणो मा महंता मदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्न हरिः ॐ मा भूर्भुवः स्वः नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुव्यामुतते नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्गस्तवे शिवाङ्गिरित्रताङ्कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा वदामसि जथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्यो भिखक अहिंस्य सर्वाञ्जं भयन्त सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत भ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुसृताः सहस्रशो वैखा गुंहेड ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नुदहार्जः सदृष्टो मृडजातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सतवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्न्योर्ज्याम् जास्यते हस्त इखवः पराता भगवो बप विजयं धनुः कपर्दिनो विशल्यो बाणवाँ उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हे तिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्वमायक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज इखुदिस्तवारे अस्मन्निधेहि तम् अवदत्याधानुष्टुभगुं सहस्राक्षसते खुधे निसिर्जसल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय दृष्णवे उभाभ्यामुतते नमो बाहुव्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो बधीरे हविकमन्तः सदामित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशांश पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शकविञ्जराय त्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राजाततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो भुवन्तये बारिवस्य
दक्षिताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्वानां पतये नमो नमः सहमानाय निव्याधीना अव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचराय अरण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघांसद्भ्यो मुषडतां पतये नमो नमो श्रीमद्भ्यो उन्नतकञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इकुमद्भ्यो धन्वायिभ्यश्चवो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्चवो नमो नम आयच्छद्भ्यो सद्भ्यश्चवो नमो नमो विसृजद्भ्यो विधीयद्भ्यश्चवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्चवो नमो नमः शयानेभ्य आसीनेभ्यश्चवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्चवो नमो नमः सभाभ्यः सभापतिभ्यश्चवो नमो नमोश्वेभ्योश्वपतिभ्यश्चवो नमो नम आव्याधिनिभ्यो विविधयन्तिभ्यश्चवो नमो नम उगणाभ्यस्त्रिगुंहतिभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्चवो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः सेनाभ्यः सेनानिभ्यश्चवो नमो नमो रथिभ्यो अरथेभ्यश्चवो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्चवो नमो नमो महद्भ्यो अर्भकेभ्यश्चवो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्चवो नमो नमः श्वानिभ्यो मृगाभ्यश्चवो नमो नमः श्वभ्यः श्वपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीरुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बरिखीयसे च नमो वृद्धाय च सवृधे च नमो ज्ञाय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्र्याय च शिभ्याय च नम ऊर्म्याय च वसवन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वर्जाय च कल्याय च नमो बन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुखेणाय च शुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो जुष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथियाय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैषन्ताय च नमः कूप्याय च वट्याय च नमो वीध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो बर्ख्याय च बर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्व्याय च फेन्याय च नमः सिकत्याय च प्रवास्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम इरिण्याय च प्रपथ्याय च नमो ब्रज्याय च
गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदज्याय च निवेक्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्भ्याय च सौर्भ्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः युक्कृद्भ्यो धानुकृद्भ्यश्चवो नमो नमो वः किरीकेभ्यो देवानागुं हृदयेभ्यो नमो विचिनवत्केभ्यो नमो विक्षीणतकेभ्यो नमः अनिरेहतेभ्यः द्रापे अन्धसस्वते दरिद्रनीललोहित आसां प्रजानां मेखां पशूनां माभिर्मारुङ्मोचनः किञ्चन ममत इमा रुद्राय तव से कवर्दिने क्षयद्वीराय प्रभरा महे मतिः यथा शमसद्विपदे चतुपदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातु ब्रह्मा जाते रुद्रशिवा तनुः शिवा विश्वाः भेखजि शिवा रुद्रस्य भेखजि तया नो मृडजीवसे परिणो रुद्रस्य हे त्रिवृणक्तु पारितवेखस्य दुर्मतिरघायोः अवस्थिरामघवद्व्यस्तानुकुवमीढवस्तोकायतनयाय मृड मीढुष्टम शिव तम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचरपिनाकं बिभ्रदा गहि विकीर्द्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहेतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् एकागुंसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि एकागुंसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपश्रिताः एकागुंसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः एकागुंसहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुशकबिञ्जरा नीलग्रीवा विलोहिताः एकागुंसहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः एकागुंसहस्रयोजने वधन्वानि तन्मसि जे पथां पथिरक्षय ऐलवृदा आयुर्युधः एकागुंसहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिणः एकागुंसहस्रयोजने वधन्वानि तन्मसि जेन्ने कुब्बिविधियन्ति पात्रे कुबिवतो जनान्ना एकागुंसहस्रयोजने वधन्वानि तन्मसि ज एतावन्त शभूयागुंसशतिशो रुद्राभितस्थिरे एकागुंसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जयति विजयकां परिकमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतिशीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्द्विग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जयकां वातैखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतिचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्द्विग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतिचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्द्विग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दध्मः हरिः ॐ माभय गुं सोमव्रते तव मनस्तनूकुविव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वसुराम्बिकया तञ्जुखस्वस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमशवदे वन्त्र्यम्बकं मा जथा नोऽभस्य संस्कारद्यथा नः श्रेयसंस्कारद्यथा नोऽभ्यवसाय जात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं मा सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान्मृत्योर्मुक्षीयमामृतात त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्राभसन्तेन परो मूजवतोतीः अवतत धन्वापि नाकावसः कृतिवासा अहि कुंसन्नः
जिवोति त्रयायुखं जमदग्नेः कश्यापस्य त्रयायुखं मा जद्देवे कुत्रयायुखं तन्नो अस्तु त्रयायुखं मा शिवो नामा शिशवादितिस्ते पिता नमस्ते अस्तु मामा हिगुंसी निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राजस्वोकाय सुब्रजास्त्वाय सुवीर्जाय हरिः ओम मा उग्रस्य भीमस्य धवान्तस्य धुनिश्शासा सह्वांश्चाभियुगवाच भिक्षिपाः स्वाहा अग्निगुंहृदयेन शनिगुंहृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जघ्ना सर्वं मदसनाभ्यामीशानं मन्युना महादेवमन्तः परिषव्येनो ग्रन्देवं वनिष्ठुना वसिष्ठ हनुः शिङ्गीनिकोश्याभ्यां मा उग्रल्लोहितेन मित्रगुं सौव्रत्येन रुद्रनन्दौर्भृत्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रश्यान्तः पार्श्वयं महादेवस्य जगृच्छर्वस्य अब्बानिष्ठु पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा स्थभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा सञ्जासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मात्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा हरिः ॐ मा बाजस्य मे प्रसव श मे प्रयतिष मे प्रसितिष मे धीतिष मे क्रतुष मे स्वर्ष मे श्लोकश मे श्रवश मे श्रुतिष मे ज्योतिष मे स्वश मे जदनेन कल्पन्ताम् प्राणश मे पानश मे व्यानश मे सुश मे चित्तञ्च आधीतञ्च मे वाक्ष मे मनश मे चक्षुष मे श्रोत्रञ्च मे दक्षश मे बलञ्च मे जदनेन कल्पन्ताम् ओजश मे सहस्य आत्मा च मे तनुष्य मे शर्म च मे बर्म च मेङ्गानि च मे स्थीनि च मे परुङ्कि च मे शरीराणि च म आयुष्य मे जरा च मे जदनेन कल्पन्ताम् ज्येष्ठ्यञ्च म आधिपत्यञ्च मे मन्युष्य मे भामश्य मे मश्य मे भस्य मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बरिघिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिक्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जदनेन कल्पन्ताम् ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुष्य मे दीर्घायुतवञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाश्च मे सुदिनञ्च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोष्य मे प्रसोष्य मे सीरञ्च मे लयश्च मे जदनेन कल्पन्ताम् शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वशीयश्च मे जसश्च मे जदनेन कल्पन्ताम् ऊर्क्ष मे सोन्ृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्निश मे सपीतिश्च मे कृकिश मे वृषिश मे जैत्रञ्च म औद्भिदियञ्च मे जदनेन कल्पन्ताम् रायश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुजवञ्च मे क्षितञ्च मे नञ्च मे क्षुच मे जदनेन कल्पन्ताम् वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविख्यच्च मे सुगञ्च मे सुपथियञ्च म ऋद्धञ्च म अरिद्धिश्च मे कृप्तञ्च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे
ऋणवशमे श्यामाकाशमे नीवाराशमे गोधूमाशमे मसूराशमे जदनेन कल्पन्ताम् अस्माशमे मृत्तिकाशमे गिरयशमे पर्वताशमे सिकताशमे वनस्पतयशमे हिरण्यञ्चमे यशमे श्यामञ्चमे लोहञ्चमे सीसञ्चमे त्रपुचमे जदनेन कल्पन्ताम् अग्निशम आपशमे वीरुधशम ओखदयशमे कृष्णपचियाशमे कृष्णपचियाशमे ग्राम्याशमे पशव आरण्याशमे वित्तञ्चमे वित्तिशमे भूतञ्चमे भूतिशमे जदनेन कल्पन्ताम् वसुशमे वसतिशमे कर्मचमे शक्तिशमेऽर्थशम एमशम इत्याचमे गतिशमे जदनेन कल्पन्ताम् अग्निशम इन्द्रशमे सोमशम इन्द्रशमे सविताशम इन्द्रशमे सरस्वतीशम इन्द्रशमे पूखाशम इन्द्रशमे बृहस्पतिशम इन्द्रशमे जदनेन कल्पन्ताम् मित्रशम इन्द्रशमे वरुणशम इन्द्रशमे धाताशम इन्द्रशमे त्वष्टाशम इन्द्रशमे मरुतशम इन्द्रशमे विश्वेशमे देवा इन्द्रशमे जदनेन कल्पन्ताम् पृथिवीशम इन्द्रशमेऽन्तरिक्षञ्चम इन्द्रशमे द्यौशम इन्द्रशमे समाशम इन्द्रशमे नक्षत्राणि शम इन्द्रशमे दिशशम इन्द्रशमे जदनेन कल्पन्ताम् अग्ं सुषमे रश्मिशमे दाभ्यशमे दीपतिशम उपागुंशमेऽन्तर्जामशम ऐन्द्रवायवशमे मैत्रावरुणशम आश्विनशमे प्रतिप्रस्थानशमे शुक्रशमे मन्थीशमे जदनेन कल्पन्ताम् आग्रयणशमे वैश्वदेवशमे ध्रुवशमे वैश्वानरशम ऐन्द्राग्नशमे महावैश्वदेवशमे मरुतुपतीयाशमे निःकेवलशमे सावित्रशमे सारस्वतशमे पात्नीवतशमे हरियोजनशमे जदनेन कल्पन्ताम् सृचशमे चमसाशमे वायव्यानि शमे द्रोणकलशमे ग्रावाणशमे धिकवणे शमे पूतवृचम आधवनीयशमे वेदिशमे वरेशमे ववृतशमे स्वगाकारशमे जदनेन कल्पन्ताम् अग्निशमे घर्मशमेऽर्कशमे सौर्यशमे प्राणशमे श्वमेधशमे पृथिवीशमे दितिशमे दितिशमे द्यौशमेऽङ्गुलया शकवरयो दिशशमे जदनेन कल्पन्ताम् व्रतञ्चमरितवशमे तपशमे संवत्सरशमे होरात्रे ऊर्वष्ठीवे बृहद्रतन्तरे शमे जदनेन कल्पन्ताम् एकाचमे तिसृशमे तिसृशमे पञ्चचमे पञ्चचमे सप्तचमे सप्तचमे नवचमे नवचम एकादशचम एकादशचमे त्रयोदशचमे त्रयोदशचमे पञ्चदशचमे पञ्चदशचमे सप्तदशचमे सप्तदशचमे नवदशचमे नवदशचम एकविगुंशतिशम एकविगुंशतिशमे त्रयोविगुंशतिशमे त्रयोविगुंशतिशमे पञ्चविगुंशतिशमे पञ्चविगुंशतिशमे सप्तविगुंशतिशमे सप्तविगुंशतिशमे नवविगुंशतिशमे नवविगुंशतिशम एकत्रिगुंशचम एकत्रिगुंशचमे त्रयस्त्रिगुंशचमे जदनेन कल्पन्ताम् चतस्रशमेष्टौ चमेष्टौ चमे द्वादशचमे द्वादशचमे षोडशचमे षोडशचमे विगुंशतिशमे विगुंशतिशमे चतुर्विगुंशतिशमे चतुर्विगुंशतिशमेष्टाविगुंशतिशमेष्टाविगुंशतिशमे द्वात्रिगुंशचमे द्वात्रिगुंशचमे षड्त्रिगुंशचमे षड्त्रिगुंशचमे चत्वारिगुंशचमे चत्वारिगुंशचमे चतुश्चत्वारिगुंशचमे चतुश्चत्वारिगुंशचमेष्टाचत्वारिगुंशचमे जदनेन कल्पन्ताम् त्र्यविशमे त्र्यवीचमे द्वितीयवार्षमे द्वितीयौहीचमे पञ्चाविशमे पञ्चावीचमे त्रिवत्सशमे त्रिवत्साचमे तुर्यवार्षमे तुर्यौहीचमे जदनेन कल्पन्ताम् पशवार्षमे पष्टौहीचम उक्षाचमे वशाचमरिखवशमे बेहशमे नडमांशमे धेनुशमे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा बसवे स्वाहा अर्पतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वैनगुंशिनाय स्वाहा विनगुंशिन आन्त्याय नाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते रान्मित्राय जन्तासि जमन ऊर्जे त्वा वृष्ये त्वा प्रजानां त्वाधिपत्याय आयुर्जदनेन कल्पतां प्राणो जदनेन कल्पतां चक्षुर्जदनेन कल्पताङ्गुश्रोत्रं जदनेन कल्पतां वाग्जदनेन कल्पतां मनोजदनेन कल्पतां आत्मा जदनेन कल्पतां ब्रह्मा जदनेन कल्पतां ज्योतिर्जदनेन कल्पताङ्गुस्वर्जदनेन कल्पतां पृष्ठं जदनेन कल्पतां जदन्यो जदनेन कल्पतां स्तोमस्य जरुष्य ऋक्षसाम च बृहच्चरथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम बेट् स्वाहा हरिः ॐ मारीचम्बा
वाचं प्रपद्ये मनो जजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये भागो जहासहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वातित्रिण्यं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जो नः प्रचोदयात् कया नश्चित्र आभुवदूति सदा वृधः सखा कया सजिष्ठया वृता कस्त्वा सत्यो मदानां मगुंहिष्ठो मत्सदन्धसः दृढा चिदारुजे वसु अभिखुणः सखीनामविता चरित्रीणां मा शतं भवा स्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृखन्न कया स्तोत्रिभ्य आभरा इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदेशं चतुपदेशन्नो मितरः शम्बरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमः शन्नो वातः पवतागुंशन्नस्तपतु शोर्जः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवरिखतु अहानिशं भवन्तु नः शगुं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्र वरुणारातहव्या शन्न इन्द्र भूखणवाजसा तौषमिन्द्र सोमा सुविताय शञ्जोः शन्नो देवीरविषय आपो भवन्तु पीतये शञ्जोरविस्रवन्तु नः स्यो न पृथिविनो भवान् ऋक्षरा निवेशनी जच्छानः शर्म सप्रताः आपो हिषामयो भुवस्तान ऊर्जे दधातनमहेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथा आपो जन यथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि त्रिते त्रिगुंहमां त्रिस्यमा चक्षुका सर्वाणि भूतानि समीक्षन्तां मां त्रिस्यहं चक्षुका सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुघा समीक्षा महे धृते त्रिगुंहमाज्योक्ते सन्दृशिभ्या संज्योक्ते सन्दृशिभ्या सम्मा नमस्ते हरसे शोचिखे नमस्ते अस्तवर्षिखे अन्यांस्ते अस्मत्तपन्तु हे तजः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते भगवन्नस्तु जतः स्वाहा समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिजं च भयं विघ्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रभवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश शरदः शतात हरिः ॐ मा स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महिजम् ॐ विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता बसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवोम् ॐ शिवो नाम सुस्वादितिस्ते पिता नमस्ते अस्तु मामाहि कुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राजस्वोखाय सुव्रजास्त्वाय सुवीर्जाय ॐ विश्वानि देव सवितर्दुरितानि परासुव चतुर्भद्रान्तन्न आसुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकभेदाना गुण्डसो यत्साम सर्वेखामेवै न मे तद्वेदाना गुण्डसेनाभिकिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु।